श्रीगणेशाय नमः प्रारम्भि विनन्ती करु गणपती विद्यादया सागरा अज्ञानत्वहरुनि बुद्धिमतिदे आराध्य मोरेश्वरा चिन्ताक्लेशदारिद्र्यदुःख अवघे देशान्तरा पाठवी हेरं रम्बा गणनायका गजमुखा भक्ता बहूतोषवी मङ्गलमूर्ति मोरया श्रीगणेशाय नमः नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुःकामार्थसिद्धये प्रथमं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यः पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्याधनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद् गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनम् महागणपतिस्तोत्रं सम्पूर्णं श्रीगजाननारप्रणमस्तु शुभं भवतु शुभं भवतु शुभं भवतु